अगजाननपद्मार्गम् गजानन महर्निशम् अनेकहे ॐ श्रीमहागणपतये नमः गुरुवे सर्वलोकानाम् भिषदे भवलोगिना निधये सर्वविद्यानाम् दक्षिणाोक्तये नमः अस्मद्गुरुचरणात् शुभ प्रभात का तथा या वीणा वरदण्ड पंडित दराय आजवे गमत्वासना या ब्रह्मा चतुशंगरा प्रवृत्तिहि देवै सवाउदिता सामापाद नर स्वधि भगवते निजे गदाढ्यावहा संसारस्वत्येवहा सत्य हरे ओ श्री महादेव की नमः ललाय करो रक्कय पांडु नमस्कार करना निभाव तुलो प्रणय

अष्टौ भुजाङ्गे महिषस्य मध्ये शशङ्खुचक्रां शरशूरधारिणीं तां दिव्ययोगे सहजातवेदसे दुर्गा जनन रक्षण मोक्ष विदाय जय तो शुंबन शुंबन शोधिनी ओ श्री नमः नम उध मधुकैभ महिषास निहते तम ्रगोचन च न मुण्टक रक्तभिजमुकांश्च तान् दुष्टशुम्भ निशुम्भमर्दिनि नन्दितामरमन्ति ते विष्टपत्रयतुष्टिकारिणि भद्रकाणि नमो कमलंु सौम्य वना महेश्वरी लीलिया कौमारी तो बुदर्पलाश नगरी चक्रयुधा वैष्णवी पाराघे घन घोर घर्भ ी च वज्रायुधा चामुण्डा विनलातरुद्रसहिता रक्षन्तु मां मातरः ॐ श्रीमहादे मृत्योस्तुल्यं त्रिलोके रसितुमतिरसा निःसृता किं न दिवा किम् वा कृष्णान्त्रिपद्वत् स्थितिनिरर्मिता विष्णुपत्या पतव्यः